चरकसंहिता चिकित्सास्थानं पञ्चमोऽध्यायः गुल्मचिकित्सितम्। अथातो गुल्मचिकित्सितं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। सर्वप्रजानां पितृवच्छरण्यः पुनर्वसुर्भूतभविष्यदीशः चिकित्सितं गुल्मनिबर्हणार्थं प्रोवाच सिद्धं वदतां वरिष्ठः। विश्लेष्मपित्तातिपरिस्रवाद्वा तैरेव वृद्धैः परिपीडनाद्वा वेगैरुदीर्णैर्विहतैरधो वा बाह्याभिघातैरतिपीडनैर्वा रूक्षान्नपानैरतिसेवितैर्वा शोकेन मिथ्या प्रतिकर्मणा वा विचेष्टितैर्वा विषमातिमात्रैः कोष्ठे प्रकोपं समुपैति वायुः। कफञ्च पित्तञ्च स दुष्टवायुरुद्धूय मार्गान् विनिबध्यताभ्यां हृन्नाभिपार्श्वोदरबस्तिशूलं करोत्यथो याति न बद्धमार्गः। पक्वाशये पित्तकफाशये वा स्थितः स्वतन्त्रः परसंश्रयो वा स्पर्शोपलभ्यः परिपिण्डितत्वाद् गुल्मो यथा दोषमुपैति नाम। बस्तौ च नाभ्यां हृदि पार्श्वयोर्वा स्थानानि गुल्मस्य भवन्ति पञ्च पञ्चात्मकस्य प्रभवन्तु तस्य वक्ष्यामि लिङ्गानि चिकित्सितैश्च। रूक्षान्नपानं विषमातिमात्रं विचेष्टितं वेगविनिग्रहश्च शोकोऽभिघातोऽतिमलक्षयश्च निरन्नता चानिलगुल्महेतुः। यः स्थानसंस्थानरुजां विकल्पं विड्वातसङ्गं गलवक्त्रशोषं श्यावारुणत्वं शिशिरज्वरै च हृत्कुक्षिपार्श्वांसशिरोरुजै च करोति जीर्णेभ्यधिकं प्रकोपं भुक्ते मृदुत्वं समुपैति यश्च वातात् स गुल्मो न च तत्र रूक्षं कषायतिक्तं कटुचोपशेते। कट्वम्लतीक्ष्णोष्णविदाहि रूक्षक्रोधातिमद्यार्कहुताशसेवा आमाभिघातो रुधिरै च दुष्टं पैत्तस्य गुल्मस्य निमित्तमुक्तम्। ज्वरः पिपासा वदनाङ्गरागः शूलं महज्जीर्यति भोजने च स्वेदो विदाहो व्रणवच्च गुल्मः स्पर्शासह पैत्तिकगुल्मरूपम्। शीतङ्गुरुस्निग्धमचेष्टनै च सम्पूर्णं प्रस्वपनं दिवा च गुल्मस्य हेतुः कफसम्भवस्य सर्वस्तु दिष्टो निचयात्मकस्य। स्थैमित्यशीतज्वरगात्रसादहृल्लासकासारुचिगौरवाणि शैत्यं मृगल्पा कठिनोन्नतत्वं गुल्मस्य रूपाणि कफात्मकस्य। निमित्तलिङ्गान्युपलभ्य गुल्मे द्विदोषजे दोषबलाबलै च व्यामिश्रलिङ्गानपरांस्तु गुल्मान् स्त्रीनादिशेदौषधकल्पनार्थम्। महारुजन् दाहपरीतमश्मवद्घनोन्नतं शीघ्रविदाहि दारुणं मनः शरीराग्निबलापहारिणं त्रिदोषजं गुल्ममसाध्यमादिशेत्। ऋतावनाहारतया भयेन विरूक्षणैर्वेगविनिग्रहैश्च संस्तम्भनोल्लेखनयोनिदोषैर्गुल्मः स्त्रियं रक्तभवोऽभ्युपैति। यः स्पन्दते पिण्डित एव नाङ्गैश्चिरात् सशूलः समगर्भलिङ्गः स रौधिरः स्त्रीभव एव गुल्मो मासे व्यतीते दशमे चिकित्स्यः। क्रियाक्रममतः सिद्धं गुल्मिनाङ्गुल्मनाशनं प्रवक्ष्याम्यत ऊर्ध्वै च योगान् गुल्मनिबर्हणान्। रूक्षव्यायामजं गुल्मं वातिकं तीव्रवेदनं बद्धविण्मारुतं स्नेहैरादितः समुपाचरेत्। भोजनाभ्यञ्जनैः पानैर्निरूहैः सानुवासनैः स्निग्धस्य भिषजा स्वेदः कर्तव्यो गुल्मशान्तये। स्रोतसां मादवं कृत्वा जित्वा मारुतमुल्बणं भित्त्वा विबन्धं स्निग्धस्य स्वेदो गुल्ममपोहति। स्नेहपानं हितं गुल्मे विशेषेणोर्ध्वनाभिजे पक्वाशयगते बस्तिरुभयै जठराश्रये।
दीप्तेऽग्नौ वातिके गुल्मे विबन्धे नीलवर्चसोः बृहणान्यन्नपानानि स्निग्धोष्णानि प्रयोजयेत्। पुनः पुनः स्नेहपानं निरूहाः सानुवासनाः प्रयोज्या वातगुल्मेषु कफपित्तानुरक्षिणा। कफो वाते जितप्राये पित्तं शोणितमेव वा यदि कुप्यति वा तस्य क्रियमाणे चिकित्सिते। यथोल्बणस्य दोषस्य तत्र कार्यं भिषग्जितम् आदावन्ते च मध्ये च मारुतं परिरक्षता। वातगुल्मे कफो वृद्धो हत्वाग्निमरुचिं यदि रुल्लासं गौरवं तन्द्राय जनयेदुल्लिखेत्तु तम्। शूलानाह विबन्धेषु गुल्मे वातकफोल्बणे वर्तयो गुटिकाश्चूर्णं कफवातहरं हितम्। पित्तं वा यदि संवृद्धं सन्तापं वातगुल्मिनः कुर्याद्विरेच्यः स भवेत् स स्नेहैरानुलोमिकैः। गुल्मो यद्यनिलादीनां कृते सम्यक् भिषग्जिते न प्रशाम्यति रक्तस्य सोऽवसेकात् प्रशाम्यति। स्निग्धोष्णेनोदिते गुल्मे पैत्तिके संसनं हितं रूक्षोष्णेन तु सम्भूते सर्पिः प्रशमनं परम्। पित्तं वा पित्तगुल्मं वा ज्ञात्वा पक्वाशयस्थितं कालविन्निर्हरेत् सद्यः सतिक्तैः क्षीरबस्तिभिः। पयसा वा सुखोष्णेन सतिक्तेन विरेचयेत् भिषगग्निबलापेक्षी सर्पिषा तैल्वकेन वा। तृष्णाज्वरपरीदाह शूलस्वेदाग्निमार्दवे गुल्मिनामरुचौ चापि रक्तमेवावसेचयेत्। छिन्नमूला विदह्यन्ते न गुल्मा यान्ति च क्षयं रक्तं हि व्यम्लतां याति तच्च नास्ति न चास्ति रुक्। हृतदोषं परिम्लानैजाङ्गलैस्तर्पितं रसैः समाश्वस्तं सशेषार्तिं सर्पिरभ्यासयेत् पुनः। रक्तपित्तातिवृद्धत्वात् क्रियामनुपलभ्य च यदि गुल्मो विदह्येत शस्त्रं तत्र भिषग्जितम्। गुरुः कठिनसंस्थानो गूढमांसान्तराश्रयः अविवर्णः स्थिरश्चैव ह्यपक्वो गुल्म उच्यते। दाहशूलार्तिसंक्षोभस्वप्ननाशारतिज्वरैः विदह्यमानैजानीयाद् गुल्मन् तमुपनाहयेत्। विदाहलक्षणे गुल्मे बहिस्तुङ्गे समुन्नते श्यावे सरक्तपर्यन्ते संस्पर्शे बस्तिसन्निभे। निपीडितोन्नते स्तब्धे सुप्ते तत्पार्श्वपीडनात् तत्रैव पिण्डिते शूले सम्पक्वं गुल्ममादिशेत्। तत्र धान्वन्तरीयाणामधिकारः क्रियाविधौ वैद्यानां कृतयोग्यानां व्यधशोधनरोपणे। अन्तर्भागस्य चाप्येतत् पच्यमानस्य लक्षणं हृत्क्रोडशूनतान्तस्थे बहिस्थे पार्श्वनिर्गतिः। पक्वः स्रोतांसि संक्लेद्य व्रजत्यूर्ध्वमधोऽपि वा स्वयं प्रवृत्तं तन्दोषमुपेक्षेत हिताशनैः। दशाहं द्वादशाहं वा रक्षन् भिषगुपद्रवान् अत ऊर्ध्वं हितं पानं सर्पिषः सविशोधनम्। शुद्धस्य तिक्तं सक्षौद्रं प्रयोगे सर्पिरिष्यते शीतलैर्गुरुभिः स्निग्धैर्गुल्मे जाते कफात्मके। अवम्यस्याल्पकायाग्नेः कुर्याल्लङ्घनमादितः मन्दोऽग्निर्वेदना मन्दा गुरुस्तिमितकोष्ठता। सोत्क्लेशा चारुचिर्यस्य स गुल्मी वमनोपगः उष्णैरेवोपचर्यश्च कृते वमनलङ्घने। योज्यश्चाहारसंसर्गो भेषजैः कटुतिक्तकैः सानाहं सविबन्धैः च गुल्मं कठिनमुन्नतम्। दृष्ट्वादौ स्वेदयेद्युक्त्या स्विन्नैः च विलयेद्भिषक् लङ्घनोल्लेखने स्वेदे कृतेऽग्नौ सम्प्रदुक्षिते। कफगुल्मी पिबेत्काले सक्षारकटुकं घृतं स्थानादपसृतं ज्ञात्वा कफगुल्मौ विरेचनैः।
सस्नेहैर्बस्तिभिर्वापि शोधयेद्दाशमूलिकैः मन्देग्नावनिले मूढे ज्ञात्वा सस्नेहमाशयम्। गुटिकाचूर्णनिर्यूहाः प्रयोज्याः कफगुल्मिनां कृतमूलं महावास्तुं कठिनं स्निमितं गुरुम्। जयेत्कफकृतं गुल्मं क्षारारिष्टाग्निकर्मभिः दोषप्रकृतिगुल्मर्तु योगं बुद्ध्वा कफोल्बणे। बलदोषप्रमाणज्ञः क्षारं गुल्मे प्रयोजयेत् एकान्तरं द्व्यन्तरं वा त्र्यहं विश्रम्य वा पुनः। शरीरबलदोषाणां वृद्धिक्षपणकोविदः श्लेष्माणं मधुरं स्निग्धं मांसक्षीरघृताशिनः। छित्त्वा छित्त्वाशयात् क्षारः क्षरत्वात् क्षारयत्यधः मन्देग्नावरुचौ सात्म्ये मध्ये सस्नेहमश्नुताम्। प्रयोज्या मार्गशुद्ध्यर्थमरिष्टाः कफगुल्मिनां लङ्घनोल्लेखनैः स्वेदैः सर्पिः पानैर्विरेचनैः। बस्तिभिर्गुटिकाचूर्णक्षारारिष्टगणैरपि श्लैष्मिकः कृतमूलत्वाद्यस्य गुल्मो न शाम्यति। तस्य दाहो हृते रक्ते शरलोहादिभिर्हितः औष्ण्यात्तैक्ष्ण्याच्च शमये दग्निर्गुल्मे कफानिलौ। तयोः शमाच्च सङ्घातो गुल्मस्य विनिवर्तते दाहे धान्वन्तरीयाणामत्रापि भिषजां बलम्। क्षारप्रयोगे भिषजां क्षारतन्त्रविदां बलम्। व्यामिश्रदोषे व्यामिश्र एष एव क्रियाक्रमः। सिद्धानतः प्रवक्ष्यामि योगान् गुल्मनिबर्हणान् त्र्यूषणत्रिफलाधान्यविडङ्गचव्यचित्रकैः कल्कीकृतैर्घृतं सिद्धं सक्षीरं वातगुल्मनुत् इति त्र्यूषणादिघृतम्। एत एव च कल्काः स्युः कषायः पाञ्चमूलिकः द्विपञ्चमूलिको वापि तद्घृतं गुल्मनुत्परम् इति त्र्यूषणादिघृतमपरम्। षट्फलं वा पिबेत् सर्पिर्यदुक्तं राजयक्ष्मणि प्रसन्नया वा क्षीरार्थं सुरया दाडिमेन वा दध्नः सरेण वा कार्यं घृतं मारुतगुल्मनुत्। हिङ्गुसंवर्चलाजाजी बिडदाडिमदीप्यकैः पुष्करव्योषधन्याकवेतसक्षारचित्रकैः षटीवचाजगन्धैलासुरसैश्च विपाचितं शूलानाहहरं सर्पिर्दध्ना चानिलगुल्मिनाम् इति हिङ्गुसौवर्चलाद्यं घृतम्। हपुषा व्योषपृथ्वीका चव्यचित्रकसैन्धवैः साजाजी पिप्पलीमूलदीप्यकैर्विपचेद्घृतम्। सकोलमूलकरसं सक्षीरदधिदाडिमं तत्परं वातगुल्मघ्नं शूलानाह विमोक्षणम्। योऽन्यर्षो ग्रहणीदोष श्वासकासारुचिज्वरान् बस्तिहृत्पार्श्वशूलैः च घृतमेतद्व्यपोहति इति हपुषाद्यं घृतम्। पिप्पल्या पिचुरध्यर्धो दाडिमाद्विपलं फलं धान्यात्मै च घृताच्छुण्ठ्याः कर्षः क्षीरै चतुर्गुणम्। सिद्धमेतैर्घृतं सद्यो वातगुल्मं व्यपोहति योनिशूलं शिरःशूलमर्शांसि विषमज्वरम् इति पिप्पल्याद्यं घृतम्। घृतानामौषधगणा य एते परिकीर्तिताः ते चूर्णयोगा वर्त्यस्ताः कषायास्ते च गुल्मिनाम्। कोलदाडिमघर्माम्बुसुरामण्डाम्लकाञ्जिकैः शूलानाहहरिपेया बीजपूररसेन वा चूर्णानि मातुलुङ्गस्य भावितानि रसेन वा कुर्याद्वर्तिः सगुटिका गुल्मानाहार्तिशान्तये। हिङ्गुत्रिकटुकं पाठां हपुषामभयां शटीम् अजमोदाजगन्धे च तिन्तिडीकाम्लवेतसौ दाडिमं पुष्करं धान्यमजाजी चित्रकं वचां द्वौ क्षारौ लवणे द्वे च चव्यै चैकत्र चूर्णयेत्। चूर्णमेतत् प्रयोक्तव्यमन्नपानेष्वनत्ययं प्राग्भक्तमथवा पेयं मध्ये नोष्णोदकेन वा।
पार्श्वहृद्बस्तिशूलेषु गुल्मे वातकफात्मके आनाहे मूत्रकृच्छ्रे च शूले च गुदयोनिजे ग्रहण्यर्षो विकारेषु प्लीह्नि पाण्ड्वामये रुचौ उरोविबन्धे हिक्कायाङ्कासे श्वासे गलग्रहे भावितं मातुलुङ्गस्य चूर्णमेतद्रसेन वा बहुशो गुटिकाः कार्याः कार्मुकाः स्युस्ततोऽधिकम् इति हिङ्वादिचूर्णं गुटिका च मातुलुङ्गरसो हिङ्गु दाडिमं बिडसैन्धवे सुरामण्डेन पातव्यं वातगुल्मरुजापहम् षटीपुष्करहिङ्ग्वम्ल वेतसक्षारचित्रकान् धान्यकै च यवानी च विडङ्गं सैन्धवं वचाम् स चव्यपिप्पलीमूलामजगन्धां स दाडिमाम् अजाजी चाजमोदाई च चूर्णं कृत्वा प्रयोजयेत् रसेन मातुलुङ्गस्य मधुशुक्तेन वा पुनः भावितं गुटिकां कृत्वा सुपिष्टाङ्कोलसंमिताम् गुल्मं प्लीहानमानाहं श्वासङ्कासमरोचकं हिक्कां हृद्रोगमर्शांसि विविधां शिरसोरुजम् पाण्ड्वामयं कफोत्क्लेशं सर्वजायि च प्रवाहिकां पार्श्वहृद्बस्तिशूलै च गुटिकैषा व्यपोहति नागरार्धफलं पिष्ट्वा द्वे फले लुञ्चि तस्य च तिलस्यैकं गुडफलं क्षीरेणोष्णेन नापिबेत् वातगुल्ममुदावर्तं योनिशूलै च नाशयेत् पिबेदेरण्डजं तैलं वारुणीमण्डमिश्रितम् तदेव तैलं पयसा वातगुल्मी पिबेन्नरः श्लेष्मण्यनुबले पूर्वं हितं पित्तानुगे परम् साधयेच्छुद्धशुष्कस्य लशुनस्य चतुष्फलं क्षीरोदकेष्टगुणिते क्षीरशेषै च नापिबेत् वातगुल्ममुदावर्तं गृध्रसीं विषमज्वरं हृद्रोगं विद्रधिं शोथं साधयत्याशु तत्पयः इति लशुनक्षीरम् तैलं प्रसन्ना गोमूत्रमारनालै यवाग्रजं गुल्मैजठरमानाहं पीतमेकत्र साधयेत् इति तैलपञ्चकम् पञ्चमूलीकषायेण सक्षारेण शिलाजतु पिबेत्तस्य प्रयोगेण वातगुल्मात् प्रमुच्यते इति शिलाजतुप्रयोगः वाट्यं पिप्पलीयूषेण मूलकानां रसेन वा भुक्त्वा स्निग्धमुदावर्ताद् वातगुल्माद् विमुच्यते शूलानाह विबन्धार्थं स्वेदयेद् वातगुल्मिनं स्वेदैः स्वेदविधावुक्तैर्नाडीप्रस्तरसङ्करैः बस्तिकर्म परं विद्याद् गुल्मघ्नं तद्धि मारुतं स्वे स्थाने प्रथमै जित्वा सद्यो गुल्ममपोहति तस्मादभीक्ष्णशो गुल्मा निरूहैः सानुवासनैः प्रयुज्यमानैः शाम्यन्ति वातपित्तकफात्मकाः गुल्मघ्ना विविधादिष्टाः सिद्धाः सिद्धिषु बस्तयः गुल्मघ्नानि च तैलानि वक्ष्यन्ते वातरोगिके तानि मारुतजे गुल्मे पानाभ्यङ्गानुवासनैः प्रयुक्तान्याशु सिद्ध्यन्ति तैलं ह्यनिलजित्परम् नीलिनीचूर्णसंयुक्तं पूर्वोक्तं घृतमेव च समलाय प्रदातव्यं शोधनं वातगुल्मिने नीलिनी त्रिवृतादन्ती पथ्याकम्पिल्लकैः सह शोधनार्थं घृतं देयं सबिडक्षारनागरम् नीलिनीं त्रिफलां रास्नां बलां कटुकरोहिणीं पचेद्विडङ्गं व्याघ्री च पलिकानि जलाढके तेन पादावशेषेण घृतप्रस्थं विपाचयेत् दध्नः प्रस्थेन संयोज्य सुधाक्षीरफलेन च ततो घृतफलं दद्याद्यवागुमण्डमिश्रितं जीर्णे सम्यग् विरिक्तं च भोजयेद्रसभोजनम् गुल्मकुष्ठोदरव्यङ्गशोफपाण्ड्वामयज्वरान् श्वित्रं प्लीहानमुन्मादं घृतमेतद्व्यपोहति इति नीलिन्याद्यं घृतम्
कुक्कुटाश्च मयूराश्च तित्तिरिक्रौचवर्तकाः शालयो मदिरासर्पिर्वातगुल्मभिषग्जितम् हितमुष्णं द्रवं स्निग्धं भोजनं वातगुल्मिनां समण्डवारुणीपानं पक्वं वा धान्यकैर्जलम् मन्देऽग्नौ वर्धते गुल्मो दीप्ते चाग्नौ प्रशाम्यति तस्मान्नातिसौहित्यं कुर्यान्नातिविलङ्घनम् सर्वत्र गुल्मे प्रथमं स्नेहस्वेदोपपादिते या क्रिया क्रियते सिद्धिं सा याति न विरूक्षिते भिषकात्यैकं बुद्ध्वा पित्तगुल्ममुपाचरेत् वैरेचनिकसिद्धेन सर्पिषा तिक्तकेन वा रोहिणीकटुकानिम्बमधुकत्रिफला त्वचः कर्षांशास्त्रायमाणा च पटोलत्रिवृतोः पले द्वे पले च मसूराणां साध्यमष्टगुणेऽम्भसि श्रुताच्छेषं घृतसमं सर्पिषश्च चतुष्पलम् पिबेत्सम्मूर्च्छितं तेन गुल्मः शाम्यति पैत्तिकः ज्वरस्तृष्णा च शूलैः च भ्रमो मूर्च्छारुचिस्तथा इति रोहिण्याद्यं घृतम् जले दशगुणे साध्यं त्रायमाणा चतुष्पलं पञ्चभागस्थितं पूतं कल्कैः संयोज्य कार्षिकैः रोहिणीकटुका मुस्ता त्रायमाणा दुरालभा कल्कैस्तामलकी वीरा जीवन्ती चन्दनोत्पलैः रसस्यामलकानायि च क्षीरस्य च घृतस्य च फलानि पृथगष्टाष्टौ दत्त्वा सम्यग् विपाचयेत् पित्तरक्तभवं गुल्मं विसर्पं पैत्तिकैर्ज्वरं हृद्रोगं कामलां कुष्ठं हन्यादेतद्घृतोत्तमम् इति त्रायमाणाद्यं घृतम् रसेनामलके क्षूणां घृतपादं विपाचयेत् पथ्यापादं पिबेत् सर्पिस्तत्सिद्धं पित्तगुल्मनुत् इति आमलकाद्यं घृतम् द्राक्षां मधुकं खर्जूरं विदारीं सशतावरीं परूषकाणि त्रिफलां साधयेत्फलसम्मितं जलाढके पादशेषे रसमामलकस्य च घृतमिक्षुरसं क्षीरमभयाकल्कपादिकम् साधयेत्तद्घृतं सिद्धं शर्कराक्षौद्रपादिकं प्रयोगात् पित्तगुल्मघ्नं सर्वपित्तविकारनुत् इति द्राक्षाद्यं घृतम् वृषं समूलमापोथ्य पचेदष्टगुणे जले शेषेष्टभागे तस्यैव पुष्पकल्कं प्रदापयेत् तेन सिद्धं घृतं शीतं सक्षौद्रं पित्तगुल्मनुत् रक्तपित्तज्वरश्वासकासहृद्रोगनाशनम् इति वासाघृतम् द्विपलं त्रायमाणाया जलद्विप्रस्थसाधितम् अष्टभागस्थितं पूतं कोष्णं क्षीरसमं पिबेत् पिबेदुपरि तस्योष्णं क्षीरमेव यथाबलं तेन निर्हृतदोषस्य गुल्मः शाम्यति पैत्तिकः द्राक्षाभयारसं गुल्मे पैत्तिके सगुडं पिबेत् लीह्यात् कम्पिल्लकं वापि विरेकार्थं मधुद्रवम् दाहप्रशमनोऽभ्यङ्गः सर्पिषा पित्तगुल्मिनां चन्दनाद्येन तैलेन मधुकस्य वा ये च पित्तज्वरहराः सतिक्ताः क्षीरवस्तयः हितास्ते पित्तगुल्मिभ्यो वक्ष्यन्ते ये च सिद्धिषु शालयो जाङ्गलं मांसं गव्याजे पयसि घृतं खर्जूरामलकं द्राक्षान् दाडिमं सपरूषकम् आहारार्थं प्रयोक्तव्यं पानार्थं सलिलं श्रुतं बलाविदारी गन्धाद्यैः पित्तगुल्मचिकित्सितम् आमान्वये पित्तगुल्मे सामे वा कफवातिके यवागूभिः खडैर्यूषैः सन्धुक्षोऽग्निर्विलङ्घिते शमप्रकोपौ दोषाणां सर्वेषामग्निसंश्रितौ तस्मादग्निं सदा रक्षेन्निदानानि च वर्जयेत् वमनौ वमनार्हाय प्रदद्यात् कफगुल्मिने स्निग्धस्विन्नशरीराय गुल्मे शैथिल्यमागते परिवेष्ट्य प्रदीप्तांस्तु बल्वजान् अथवा कुशान् विषक्कुम्भे समावाप्य
गुल्मं घटमुखे न्यसेत्। सङ्गृहीतो यदा गुल्मस्तदा घटमथोद्धरेत्। वस्त्रान्तरं ततः कृत्वा भिन्द्याद्गुल्मं प्रमाणवित्। विमार्गाजपदादर्शैर्यथालाभं प्रपीडयेत्। मृद्नीयाद्गुल्ममेवैकं न त्वन्त्रहृदयं स्पृशेत्। तिलैरण्डातसी बीजसर्षपैः परिलिप्य च श्लेष्मगुल्ममयः पात्रैः सुखोष्णैः स्वेदयेद्भिषक्। सव्योषक्षारलवणं दशमूलीश्रुतं घृतं कफगुल्मै जयत्याशु सहिङ्गुबिडदाडिमम् इति दशमूलीघृतम्। भल्लातकानां विपलं पञ्चमूलं फलोन्मितं साध्यं विदारी गन्धाद्यमापोथ्य सलिलाढके। पादशेषे रसे तस्मिन् पिप्पलीन्नागरं वचां विडङ्गं सैन्धवं हिङ्गु यावशूकं बिडं शटीं। चित्रकं मधुकं रास्नां पिष्ट्वा कर्षसमं भिषक्। प्रस्थं च पयसो दत्त्वा घृतप्रस्थं विपाचयेत्। एतद्भल्लातकघृतं कफगुल्महरं परं प्लीहपाण्ड्वामयश्वासग्रहणीरोगकासनुत् इति भल्लातकाद्यं घृतम्। पिप्पलीमूलचव्यचित्रकनागरैः पलिकैः सयवक्षारैर्घृतप्रस्थं विपाचयेत्। क्षीरप्रस्थं च तत्सर्पिर्हन्ति गुल्मं कफात्मकं ग्रहणीपाण्डुरोगघ्नं प्लीहकासज्वरापहम् इति क्षीरषट्फलकं घृतम्। त्रिवृतान् त्रिफलान् दन्तीन् दशमूलं फलोन्मितं जले चतुर्गुणे पक्त्वा चतुर्भागस्थितं रसं। सर्पिरेरण्डजं तैलं क्षीरै चैकत्र साधयेत्। स सिद्धो मिश्रकस्नेहः स क्षौद्रः कफगुल्मनुत्। कफवातविबन्धेषु कुष्ठप्लीहोदरेषु च प्रयोज्यो मिश्रकः स्नेहो योनिशूलेषु चाधिकम् इति मिश्रकः स्नेहः। यदुक्तं वातगुल्मघ्नं स्रंसनं नीलिनीघृतं द्विगुणं तद्विरेकार्थं प्रयोज्यं कफगुल्मिनां। सुधाक्षीरद्रवे चूर्णं त्रिवृतायाः सुभावितं कार्षिकं मधुसर्पिभ्यां लीढ्वा साधु विरिच्यते। जलद्रोणे विपक्तव्या 20 पञ्चचाभयाः दन्त्याः फलानि तावन्ति चित्रकस्य तथैव च। अष्टभागावशेषन्तु रसं पूतमधिक्षिपेत्। दन्तीसमं गुडं पूतं क्षिपेत् तत्राभयाश्च ताः। तैलार्धकुडवै चैव त्रिवृतायाश्चतुष्फलं चूर्णितं फलमेकं तु पिप्पली विश्वभेषजम्। तत्साध्यं लेहवच्छीते तस्मिंस्तैलसमं मधु क्षिपेच्चूर्णफलै चैकं त्वगेलापत्रकेशरात्। ततो लेहफलं लीढ्वा जग्ध्वा चैकां हरीतकीं सुखं विरिच्यते स्निग्धो दोषप्रस्थमनामयम्। गुल्मं श्वयथुमर्षांसि पाण्डुरोगमरोचकं हृद्रोगं ग्रहणीदोषं कामलां विषमज्वरम्। कुष्ठं प्लीहानमानाहमेषा हन्त्युपसेविता निरत्ययः क्रमश्चास्या द्रवो मांसरसौदनः इति दन्तीहरीतकी। सिद्धाः सिद्धिषु वक्ष्यन्ते निरूहाः कफगुल्मिनाम् अरिष्टयोगाः सिद्धाश्च ग्रहण्यर्षश्चिकित्सिते। यच्चूर्णं गुटिकायाश्च विहिता वातगुल्मिनां द्विगुणक्षारहिङ्वम्लवेतसास्ताः कफे हिताः। य एव ग्रहणीदोषे क्षारास्ते कफगुल्मिनां सिद्धा निरत्ययाः शस्ता दाहस्त्वन्ते प्रशस्यते। प्रपुराणानि धान्यानि जाङ्गला मृगपक्षिणः कौलत्थो मुद्गयूषश्च पिप्पल्या नागरस्य च। शुष्कमूलकयूषश्च बिल्वस्य वरुणस्य च चिरबिल्वाङ्कुराणाय च यवान्याश्चित्रकस्य च। बीजपूरकहिङ्वम्लवेतसक्षारदाडिमैः तक्रेण तैलसर्पिर्भ्यां व्यञ्जनान्युपकल्पयेत्। पञ्चमूलीश्रुतं तोयं पुराणं वारुणीरसं कफगुल्मी पिबेत् काले जीर्णं माध्वीकमेव वा।
यवानी चूर्णितं तक्रं बिडेन लवणीकृतं पिबेत् सन्दीपनं वात कफमूत्रानुलोमनम् संचितः क्रमशो गुल्मो महावास्तुपरिग्रहः कृतमूलः शिरानद्धो यदा कूर्म इवोन्नतः दौर्बल्यारुचिरुल्लासकासवम्यरतिज्वरैः तृष्णातन्द्राप्रतिश्यायैर्युज्यते न स सिद्ध्यति गृहीत्वा सज्वरश्वासं वम्यतिसारपीडितं हृन्नाभिहस्तपादेषु शोफः कर्षति गुल्मिनम् रौधिरस्य तु गुल्मस्य गर्भकालव्यतिक्रमे स्निग्धस्विन्नशरीरायै दद्यात् स्नेहविरेचनम् पलाशक्षारपात्रे द्वे पात्रे तैलसर्पिषोः गुल्मशैथिल्यजननीं पक्त्वा मात्रां प्रयोजयेत् प्रभिद्येत न यद्येवं दद्याद्योनिविशोधनं क्षारेण युक्तं पललं सुधाक्षीरेण वा पुनः आभ्यां वा भावितान् दद्याद्योनौ कटुकमत्स्यकान् वराहमत्स्यपित्ताभ्याल्लक्तकान् वा सुभावितान् अधोहरैश्चोर्ध्वहरैर्भावितान् वा समाक्षिकैः किण्वं वा सगुणक्षारं दद्याद्योनिविशोधनं रक्तपित्तहरं क्षारं लेहयेन्मधुसर्पिषा लशुनं मदिरां तीक्ष्णां मत्स्यांश्चास्यै प्रदापयेत् बस्तिं सक्षीरगोमूत्रं सक्षारं दाशमूलिकम् अदृश्यमाने रुधिरे दद्याद्गुल्मप्रभेदनं प्रवर्तमाने रुधिरे दद्यान्मांसरसौदनं घृततैलेन चाभ्यङ्गं पानार्थं तरुणीं सुरां रुधिरेति प्रवृत्ते तु रक्तपित्तहरीः क्रियाः कार्या वातरुगार्तायाः सर्वा वातहरीः पुनः घृततैलावसेकांश्च तित्तिरींश्चरणायुधान् सुरां समण्डां पूर्वै च पानमम्लस्य सर्पिषः प्रयोजयेदुत्तरं वा जीवनीयेन सर्पिषा अतिप्रवृत्ते रुधिरे सतिक्तेनानुवासनम् तत्र श्लोकाः स्नेहः स्वेदः सर्पिर्बस्तिश्चूर्णानि बृहणं गुडिकाः वमनविरेकौ मोक्षः क्षतजस्य च वातगुल्मवताम् सर्पिः सतिक्तसिद्धं क्षीरं प्रस्रंसनं निरूहाश्च रक्तस्य चावसेचनमाश्वासनसंशमनयोगाः उपनाहनं सशस्त्रं पक्वस्याभ्यन्तरप्रभिन्नस्य संशोधनसंशमने पित्तप्रभवस्य गुल्मस्य स्नेहस्वेदो भेदो लङ्घनमुल्लेखनं विरेकश्च सर्पिर्बस्तिर्गुटिकाश्चूर्णमरिष्टाश्च सक्षाराः गुल्मस्यान्ते दाहः कफजस्याग्रेपनीतरक्तस्य गुल्मस्य रौधिरस्य क्रियाक्रमः स्त्रीभवस्योक्तः पथ्यान्नपानसेवा हेतूनां वर्जनै यथास्मै च नित्यै चाग्निसमाधिः स्निग्धस्य च सर्वकर्माणि हेतुर्लिङ्गं सिद्धिः क्रियाक्रमः साध्यता न योगाश्च गुल्मचिकित्सितसंग्रह एतावान् व्याहृतोऽग्निवेशस्य इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते चिकित्सितस्थाने गुल्मचिकित्सितन्नाम पञ्चमोऽध्यायः।